कदाचन व्रजशिशुभिः समं भवान् वनाशने विहितमतिप्रगेतरां समावृतो बहुतरवत्समण्डलैः सथेमनै निरगमदीशजेमनैः विनिर्यतस्तव चरणाम्बुजद्वयाद् उदञ्चितं त्रिभुवनपावनं रजः महर्षयः पुलगधरैः कलेबरैः उदूहिरे धृतभवदीक्षणोत्सवाः प्रचारयत्यविरलशात्वले तले पशून् विभो भवति समं कुमारकैः अघासुरो न्यरुणदगाय वर्तनीं भयानकः सबदिशयानकाकृतिः महाचलप्रतिमतनोर्गुहानिभप्रसारित प्रतितमुखस्य कानने मुखोदरं विहरणकौतुकाद्गताः कुमारगा किमपि विदूरगे त्वयि प्रमादद प्रविशति पन्नगोदरं क्वदत्तनौ पशुपकुलेत्सवात्सके विदन्निदं त्वमपि विवेशितप्रभो सुहृज्जनं विशरणमाशु रक्षितुं गलोदरे विपुलितवर्ष्मणा त्वया महोरगे लुटति निरुद्धमारुते द्रुतं भवान् विदलितकण्डमण्डलो विमोचयन् पशुपशून् विनिर्ययो क्षणं दिवि त्वदुभगमार्तमास्थितं महासुरप्रभवमहो महो महत् विनिर्गते त्वयि तु निलीनमञ्जसा नभस्थले नृतुरतो जगुःसुराः सविस्मयैः कमलभवादिभिः सुरैः अनुद्धृतस्तदनुकतः कुमारकैः दिने पुनस्तरुणदशामुपेयुषि स्वकैर्भवान् अतनुत भोजनोत्सवं विषानिकाम् अपि मुरलीं निदम्बके निवेशयन् कबलधरः कराम्बुजे प्रहासयन् कलवचनैः कुमारकान् बुभोजित त्रिदशगणैर्मुदानुतः सुकाशनद्विह तव गोपमण्डले महाशनात् प्रियमिव देवमण्डले इति स्तुतस्त्रिदशवरैर्जगत्पते मरुत्पुरी निलय गदात् प्रपाहि मां सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।